नमो नमः मम नाम सू अहम स्वसित राजा नरेन्द्र खान महिला महाविद्याल संस्कृत स्नातक द्वितीय विश्व संस्कृत विश्वस्कृत उपलक्ष्य अीत प्रस्तौम अच्युत रामना श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभा माधवम् माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरम् देवकी नन्दनं नन्दजं स्यन्दधे विष्णवे जेष्णवे शङ्खिने चक्रिणे रुक्मिणीरागिणे जानकी जाने वल्लवी वल्लभायार्चितायात्मने कंसविद्वंशिने वंशिने ते नमः गोविन्द हे रामनारायण श्रीपतेवासुदेवाचिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकाना राक्षसोक्षोभितः सीतया शोभितो दण्डकारण्यभोपुण्यताकारणः लक्ष्मणेनान्वितो वानरे सेवितो गस्त्यसम्पूजितो राघव पातु माम् धेनुकारिष्टहानिष्टकृद्वेषिणं केशिहाकं सहृद्वंशिकावादकः पूतना कोपकस्सूरजाखेलना बालगोपालक पातु मां सर्वदा अच्युतस्याष्टकं यपठेदिष्टदं प्रेमत प्रत्यहं पुरुषसस्पृहं वृत्यतसुन्दरं वेद्यविश्वम्भरं तस्य वश्य हरिर्जायते सत्तरम् तस्य वश्य